हद श्रीमद् रामायणे आदिकाव्ये सुन्दरकाण्डे दशमः सर्गः। तत्र दिव्योपमं मुख्यं स्फाटिकं रत्नभूषितम् आवेक्षमाणो हनुमान् ददर्श शयनासनम्। दान्तकाञ्चन चित्राङ्गैर्वैडूर्यैश्च वरासनैः महार्हसत्तरणोपेतैरुपपन्नं महादनैः। तस्य चैकतमे देशे सौग्र्यमाला विभूषितं ददर्श पाण्डुरच्चित्रं ताराधिपतिसन्निभम् जातरूपपरिक्षिप्तं चित्रभानुसमप्रभम् अशोकमाला विततं ददर्श परमासनम् वालव्यजनहस्ताभिर्विद्यमानं समन्ततः गन्धैश्च विविधैर्जुष्टं वरधूपेन धूपितं परमास्तरणास्तीर्णम् आविकाजिनसंवृतं दामाभिर्वरामाल्यानां समन्तादुपशोभितम् तस्मिन् जीमूतसङ्काशं प्रदीप्तोत्तमकुण्डलं लोहिताक्षं महाबाहुं महारजतवाससं लोहितेनानालुप्ताङ्गं चन्दनेन सुगन्धिना सञ्जारक्तमिवाकाशे तोयदं सतिष्कदन् वृत्तमाभरणैर्दिव्यैः सुरूपं कामरूपिणम् सवृक्षवनगुल्माढ्यं प्रसुप्तमिव मन्दरं क्रीडित्वोपरतं रात्रौ वराभरणभूषितं प्रियं राक्षसकन्यानां राक्षसानां सुखावहं पीत्वाप्युपरतं चापि ददर्श स महाकपिः भास्वरे शयने वीरं प्रसुप्तं राक्षसाधिपम् निःश्वसन्तं यथा नागं रावणं वानरर्षभः आसाद्य परमोद्विग्नः सोपसर्पत्सुकीतवत् अधारोहणमासाद्य वेदिकान्तरमाश्रितः सुप्तं राक्षसशार्दूलं प्रेक्षते स्म महाकपिः शुशुभे राक्षसेन्द्रस्य स्वपतस्य यनोत्तमं गन्धहस्तिनि संविष्टे यदा प्रस्रवणमहत् काञ्चनाङ्गदसन्नद्धौ ददर्श स महात्मनः विक्षिप्तौ राक्षसेन्द्रस्य भुजा विद्रध्वजपोममो ऐरावत विषाणाग्रैरापीडनकृतव्रणौ वज्रोल्लिखितपीनांशौ विष्णुचक्रपरीक्षितौ पीनौ समसुजान्तांशौ सगन्तौ बलसंयुतौ सुलक्षणनखाङ्गुष्टौ स्वङ्गुलीतललक्षितौ संहातौ परिगाकारौ वृत्तौ करिकरोपमौ विक्षिप्तौ शयने शुभ्रे पञ्चशीर्षाविवोरगौ ससक्षतजकल्पेन सुशीतेन सुगन्धिना चन्दनेन पराच्येन स्वनुलिप्तौ स्वलङ्कृतौ उत्तमश्रीविमृदितौ गन्धोत्तमनिषेवितौ यक्षपन्नगगन्धर्वा देवदानवराविणौ ददर्श स कपिस्तस्य बाहुशयनः संस्थितौ मन्दरस्यान्तरे सुप्तौ महाहीरुषिताविव ताभ्यं स परिपूर्णाभ्यां भुजाभ्यां राक्षसेश्वरः शुशुभे चलसङ्काशः शृङ्गाभ्यामिव मन्दरः चूतपन्नानाघसुरभिर्वकुलोत्तमसंयुतः मृष्टान्नरससंयुक्ताः पानगन्धपुरःसरः तस्य राक्षससिंहस्य निच्चक्राममहामुखात् शयनास्य विनाश्वासः पुरयन्निव तद्गृहम्
मुक्तामणिविचित्रेण काञ्चनेन विराजितम् मुकुटेन प्रवृत्तेन कुण्डलोज्ज्वलिताननम् रक्तचन्दनदिग्धेन तदाहारेण शोभिना पीनायत विशालेन वक्षसाभिविराजितम् पाण्डरेणापविद्येन क्षौमेण क्षतजेक्षणम् महार्हेण सुसंवीतम् पीत्योनोत्तमवाससा माशरासी प्रतीकाशम् निःश्वसन्तम् भुजङ्गवत् गाङ्गे महति तोयान्ते प्रसुप्तमिव कुञ्जरम् चतुर्भिः काञ्चनैर्दीप्तैर्दीप्यमान चतुर्दिशम् प्रकाशीकृत सर्वाङ्गम् मेघं विद्युद्गणैरिव पादमूलगताच्चापि ददर्श सुमाहात्मनः पत्नी स प्रियभार्यस्य तस्य राक्षपतेर्गृहे शशिप्रकाशवदनाच्चारुकुण्डलभूषिताः आम्लानमाल्याभरणार्ददर्श हरियूतपः नृत्तवादत्र कुशला राक्षसेन्द्रभुजाङ्कगाः वराभरणधारिण्यो निषण्णा ददृशे हरिः वज्रवैडूर्यगर्भाणि श्रवणां तेषु योषितां ददर्श तापनीयानि कुण्डलान्यं गदानि च तासां चन्द्रोपमैर्वक्त्रैर्शुभैर्ललितकुण्डलैः विरराजविमानं तत् नवस्तारगणैरिव मदव्यायामकिन्नास्ता राक्षसेन्द्रस्य योषितः तेषु तेष्ववाकाशेषु प्रसुप्तास्तनुमध्यमाः अङ्गहारैस्तथैवान्या कोमलैर्नृत्तशालिनी विन्यस्तु शुभसर्वाङ्गी प्रसुप्ता वरवर्णिनी काचिद्वीणां परिष्वज्य प्रसुप्ता सम्प्रकाशते महानदी प्रकीर्णेव नलिनी पोतमाश्रिता अन्या कक्षगे गतेनैव मड्डुकेनासिते क्षणः प्रसुप्ता भामिनी भाति पालपुत्रेव वत्सला पटाहं चारु सर्वाङ्गी पीड्यसेते सुबस्तिनी चिरस्य रमणं लब्ध्वा परिष्वज्येय भामिनी काचिद्वंशं परिष्वज्य सुप्ता कमललोचना रहं प्रियतमं गृह्य सकामेव च कामिनी विपञ्चिं परिगृह्यान्या नियता नृत्तशालिनी निद्रावशमनुप्राप्ता सहा कान्तेव भामिनी अन्या कनकशङ्काशैर्मृदुपीनैर्मनोरमैः मृदङ्गं परिपीड्याङ्गैः प्रसुप्ता मत्तलोचना भुजपार्श्वान्तरस्तेन कक्षगेन कृशोधरी पणवेन सहा निन्द्या सुप्ता मदकृतश्रमा डिण्डिमं परिगृह्यान्या तदैवास्तकडिण्डिमा प्रसुप्ता तरुणं वत्सम् उपगुह्येव भामिनी काचिदाडम्बरं नारी भुजसंयोगपीडितं कृत्वा कमलपत्राक्षी प्रसुप्ता मदमोहिता कलसीमपविद्यान्या प्रसुप्ता भाति भामिनी वसन्ते पुष्पशबला मालेव परिमार्जिता पाणिभ्यां च कुचौ काचित् सुवर्णकलशोपमम् उपगुह्याबला सुप्ता निद्राबलपराजिता अन्या कमलपत्राक्षी पूर्णेन्दुसदृशानना अन्या मालिङ्ग्य शुश्रोणिं प्रसुप्ता मदविह्वला आतोद्यानि विचित्राणि परिष्वज्य वरस्त्रियः निपीड्य च कुचैः सुसुप्ता कामिन्यः कामुकानि वा
तासामेकान्तविन्यस्ते शयानां शयने शुभे ददर्श रूपसम्पन्नाम् अपरां कपि स्त्रियम् मुक्तामणिसमायुक्तैर्भूषणैः सुविभूषिताम् विभूषयन्तीमिव तत् स्वयश्रिया भवनोत्तमम् गौरीं कनकवर्णाङ्गीम् इष्टामन्तःपुरैश्वरीम् कपिर्मन्दोदरीं तत्र शयानां चारुरूपिणीम् सतां दृष्ट्वा महाबाहुर्भूषितां मारुतात्मजः तर्कयामास सीतेति रूपयौवन सम्पदा हर्षेण महता युक्तं ननन्द हर्यूतपः आस्फोटयामास चुचुम्बपुच्छं ननन्द चिक्रीड जगौ जगाम स्तम्भानरोहन् निपपात भूमौ निदर्शयन् स्वां प्रकृतिं कपीनाम् इत्यार्षे श्रीमद् रामायणे आदिकाव्ये सुन्दरकाण्डे दशमः सर्गः। अथ श्रीमद् रामायणे आदिकाव्ये सुन्दरकाण्डे एकादश सर्गः। अवधूय च तां शुद्धिं बभूवास्थितस्तदा जगाम चापरां चिन्तां सीतां प्रति महाकपिः न रामेण वियुक्ता सा स्वप्तुमर्हति भामिनी न भोक्तं नप्यलङ्कर्तुं न पानमुपसेवितुं नान्यं नरमुपस्थातुं सुराणामपि चेश्वरं न हि रामसः कच्चित् विद्यते त्रिदशेष्वपि अन्येयमति निश्चित्या पानभूमौ च चासरा क्रीडितेन पारक्लान्ता गीतेन च तथा पराः नृत्येन चापराक्लान्ता पानविप्रहतास्तदा मुरुजेषु मृदङ्गेषु पीटिकासु च संस्थिताः तथास्तरणमुख्येषु संविष्टाच्च परास्त्रियः अङ्गनानां सहस्रेण भूषितेन विभूषिणैः रूपसल्लापशीलेन युक्तगीताद्भाषिणा देशकालाभियुक्तेन युक्तवाक्याभिधायिना रताभिरतसंसुप्तं ददर्श हर्यूतपः तासां मध्ये महाभाषो शुशुभे राक्षसेश्वरः गोष्ठे महति मुख्यानां गवां मध्ये यदा वृषः स राक्षसेन्द्रः शुशुभे ताभिः परिवृतः स्वयं करेणुभिर्यत्तारण्ये परिकीर्णो महाद्वीपः सर्वकामैरुपेताञ्च पानभूमिं महात्मनः ददर्श हरिशार्दूलस्तस्य रक्षपतेर्गृहे मृगाणां मशीनानां च वराहाणां च भागशः तत्रन्यस्तानि मांसानि पानभूमौ ददर्श सः रौक्ष्मेषु च विशालेषु भाजनेष्वर्धभक्षितान् ददर्श हरिशार्दूलो मयूरान् कुक्कुटांस्तथा वराहवाद्राणसकान् दधिसौरच्चलायुतान् शल्यान् मृगमयूरान् च हनुमानानववैक्षत क्रकरान् विविधान् सिद्धान् चकोरानर्धभक्षितान् महिषानेकशल्यान् च चागान् च कृतनिष्ठितान् लेह्यानुच्चवाचान् पेयान् भोज्यानि विविधानि च तदाम्ललोवणन्तोस्तैर्विविधैरागषाढवैः हारनूपुरकेयूरैरपविधैर्महादनैः पानभाजनविक्षिप्तैः फलैश्च विविधैरपि
कृतपुष्पोपहाराभूरधिकं पुष्यति श्रियम् तत्र तत्र च विनस्तैः सुश्लिष्टैः शयनासनैः पानभूमिर्विना वह्निम् प्रदीप्तेवोपलक्ष्यते बहुप्रकारैर्विविधैर्वरसंस्कारसंस्कृतैः मांसैः कुशलसंयुक्तैः पानभूमिगतैः पृथक् दिव्या प्रसन्ना विविधासुरा कृतसुरा अपि शर्करा सवमाध्विकपुष्पासवफलासवाः वासचूर्णैश्च विविधैर्दृष्टास्तैस्तैः पृथक् पृथक् सन्तता शुशुभे भूमिर्मालैश्च बहुसंस्थितैः हिरण्मयैश्च विविधैर्भाजनैः स्फाटिकैरपि जाम्बूनदमयैश्चाञ्चैकरकैरभिसंवृता राजतेषु च कुम्भेषु जाम्बूनदमयेषु च पानश्रेष्ठं तदा भूरि कपिस्तत्र ददर्शः सोपस्याच्चत कुम्भानि श्रीधोर्मणिमायनि च राजतानि च पूर्णानि भाजनानि महाकपिः क्वचिदार्धवशेषाणि क्वचित् पीतानि सर्वशः क्वचिन्नैव प्रपीतानि पानानि स ददर्शः क्वचित् भक्ष्याञ्च विविधान् क्वचित् पानानि भागशः क्वचिदान्नवशेषाणि पश्यन्त्वयि विचचारः क्वचित् प्रभिन्नैकरकैः क्वचिदालोलितैर्घटैः क्वचित् सम्पृक्तमाल्यानि जलानि च फलानि च शयनान्यत्र नारीणां शुभ्राणि बहुधा पुनः परस्परं समाश्लिष्य काचित् सुप्ता वराङ्गना काचिच्च वस्त्रमन्यस्या स्वपञ्चा परिधाय च आहृत्य चाबालः सुप्ता निद्रा बलपराजिता तासामुच्छ्वाससवातेन वस्त्रं माल्यं च गात्रजम् नात्यर्धं स्पन्दते चित्रं प्राप्य मन्दमिवानिलम् चन्दनस्य शीतस्य सीधोर्मधुरसस्य च विविधस्य मालस्य धूपस्य विविधस्य च बहुता मारुतस्तत्र गन्धं विविधमुद्वहन् रसानां चन्दनानां च धूपानां चैव मूर्छितः प्रभवौ सुरभिर्गन्धर्विमाने पुष्पके तदा श्यामवधातास्त्रन्या काचित्कृष्णा वराङ्गनाः काचित् काञ्चनवर्णाङ्ग्यप्रमथा राक्षसालये तासां निद्रावसत्वाच्च मदनेन विमोचितम् पद्मिनीनां प्रसुप्तानां रूपमासीद्यथैव हि एव सर्वमशेषेण रावणान्तःपुरं कपिः ददर्श सुमहातेजान्न ददर्श च जानकीं निरीक्षमाणस्य तदा स्त्रियः समहाकपिः जगाम महतीं चिन्तां धर्मसाध्वसशङ्कितः परधारावरोधस्य प्रसुप्तस्य निरीक्षणम् इदं खलु मम ताज्यं धर्मलोपं करिष्यति न हि मे परधाराणं दृष्टिर्विषयवर्तिनी अयं चात्र मया दृष्टः परधारपरिग्रहः तस्य प्राधूरपुच्चिन्ता पुनरन्यामनस्विनः निश्चितैकान्तचित्तस्य कार्यनिश्चयदर्शिनी कामं दृष्ट्वा मया सर्वार्विश्वस्ता रावणस्त्रियः न हि मे मनसा किञ्चित् वैकृत्यमुपपद्यते
मनो हि हेतुः सर्वेषाम् इन्द्रियाणां प्रवर्तने शुभाशुभास्वसस्तासु तच्च मे सुव्यवस्थितम् नान्यत्र हि मया शक्या वैदेही परिमार्गितुम् स्त्रियो हि स्त्रीषु दृश्यन्ते सदा सम्परिमार्गमेणे यस्य सत्त्वस्य या योनिस्तस्यां तत्परिमार्ग्यते न शक्या प्रमदा नष्टा मृगीषु परिमार्गितुम् तदिदं मार्गितं तावत् शुद्धेन मनसा मया रावणान्तःपुरं सर्वं दृश्यते न च जानकी देवगन्धर्वकन्याश्च नागकन्याश्च वीर्यवान् अवेक्षमाणो हनुमान् नैवापश्यत जानकीं तामुपश्यन् कपिस्तत्र पश्यञ्चान्यावरस्त्रियः अपक्रम्य तदा वीरप्राध्यातुमपचक्रमे स भूयस्तु परं श्रीमान् मारुतिर्यत्नमास्थितः आपानभूमिमुत्सृज्य तद्विचेतुं प्रचक्रमे इत्यार्षे श्रीमद् रामायणे आदिकाव्ये सुन्दरकाण्डे 11 सर्गः।